भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम वेदो वेदवेदांगो वेदविद्वहि आचार्यं त्वं प्रणमाम्यहम्। ओम विश्वानि देव सवितर्तुर्यानि वरासुवा यद्भद्रं तन्नमासुवा। ओम शांति शांति शांति। ओम अग्निमीळे पुरोहितं यज्ञस्य देवमुत्प्रियं होतारं रत्नधातमम् अग्निः पूर्वेभिर्षितिर्यो नूतनैरुता स देवाङ्गेह वक्ष्यति अग्निवारैमश्नवत् कोशमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरम् विश्वतः परिपूरसि स देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत् यदङ्गदासुषे त्वमग्ने भद्रं करिष्यसि तवेतत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया वयं नमो भरन्तयेमसि राजन्तमध्वराणां गोपामृतस्य वीरिं वर्धमानं स्वेदने सनत्पितेव सुन्दरे अग्ने सूर्यायतो भव सजस्वानस्वस्तये। ओम शांति शांति शांतिः। ओम विद्माशयस्य पितरं पर्जन्यं शतकृष्णं तेनादेकं ते शङ्करं पृथिव्यां ते निषेचनं परिष्टे अस्तु वादिति विद्माशयस्य पितरं विक्रं शतकृष्णं तेनादेकं ते शङ्करं पृथिव्यां ते निषेचनं परिष्टे अस्तु वादिति विद्माशयस्य पितरं वरुणं शतकृष्णं तेनादेकं ते शङ्करं पृथिव्यां ते निषेचनं परिष्टे अस्तु वादिति विद्माशयस्य पितरं चन्द्रं शतकृष्णेन ते शङ्करं पृथिव्यां ते निषेचनं परिष्टे अस्तु वादिति विद्माशयस्य पितरं सूर्यं शतकृष्णं तेनादेकं ते शङ्करं पृथिव्यां ते निषेचनं परिष्टे अस्तु वादिति। ओम शांति शांति शांतिः। ओम एकाचमे दशचमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः त्वेचमे विंशतिश्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः त्रिंशच्चमे त्रिंशच्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः चतुर्षच्चमे चत्वारिंशच्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः पञ्चचमे पञ्चाशच्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः षट्चमे षष्टिश्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः सप्तचमे सप्ततिश्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः अष्टचमे अशीतिश्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः नवचमे नवतिश्चमे अभवत्कारौषधे मृतजातरुतावरि मधुमे मधुराकरः
अग्ने यत्ते हरस्तेन तं प्रतिहर यो अस्मान् द्वेष्टियं वयं द्विष्मः अग्ने यत्ते अर्चिस्तेन तं प्रत्यर्च यो अस्मान् द्वेष्टियं वयं द्विष्मः अग्ने यत्ते शोचिस्तेन तं प्रतिशोच यो अस्मान् द्वेष्टियं वयं द्विष्मः अग्ने यत्ते तेजस्तेन तम तेजसं कृणु यो अस्मान् द्वेष्टियं वयं द्विष्मः ॐ शान्ति शान्ति शान्तिः ॐ वायो यत्ते तपस्तेन तं प्रतितपः यो अस्मान् द्वेष्टियं वयं द्विष्मः वायो यत्ते हरस्तेन तं प्रतिहर यो अस्मान् द्वेष्टियं वयं द्विष्मः वायो यत्ते अर्चिस्तेन तं प्रत्यर्च यो अस्मान् द्वेष्टियं वयं द्विष्मः वायो यत्ते शोचिस्तेन तं प्रतिशोच यो अस्मान् द्वेष्टियं वयं द्विष्मः वायो यत्ते तेजस्तेन तम तेजसं कृणु यो अस्मान् द्वेष्टियं वयं द्विष्मः ॐ शान्ति शान्ति शान्तिः ॐ सूर्ये यत्ते तपस्तेन तं प्रतितपः यो अस्मान् द्वेष्टियं वयं द्विष्मः सूर्ये यत्ते हरस्तेन तं प्रतिहर यो अस्मान् द्वेष्टियं वयं द्विष्मः सूर्ये यत्ते अर्चिस्तेन तं प्रत्यर्च यो अस्मान् द्वेष्टियं वयं द्विष्मः सूर्ये यत्ते शोचिस्तेन तं प्रतिशोच यो अस्मान् द्वेष्टियं वयं द्विष्मः सूर्ये यत्ते तेजस्तेन तम तेजसं कृणु यो अस्मान् द्वेष्टियं वयं द्विष्मः ॐ शान्ति शान्ति शान्तिः ॐ चन्द्र यत्ते तपस्तेन तं प्रतितपः यो अस्मान् द्वेष्टियं वयं द्विष्मः चन्द्र यत्ते हरस्तेन तं प्रतिहर यो अस्मान् द्वेष्टियं वयं द्विष्मः चन्द्र यत्ते अर्चिस्तेन तं प्रत्यर्च यो अस्मान् द्वेष्टियं वयं द्विष्मः चन्द्र यत्ते शोचिस्तेन तं प्रतिशोच यो अस्मान् द्वेष्टियं वयं द्विष्मः चन्द्र यत्ते तेजस्तेन तम तेजसं कृणु यो अस्मान् द्वेष्टियं वयं द्विष्मः ॐ शान्ति शान्ति शान्तिः ॐ यैकं देवमेकं तं वेद अद्वितीयो अद्वितीयश्च ततो नाप्युच्यते न पञ्चमो न षष्ठः सप्तमो नाप्युच्यते नाष्टमो न नवमो दशमो नाप्युच्यते स सर्वस्मै विनश्यति यच्च प्राणि यच्च न तमेवं निगतं सः स एष एक एव हृदेक एव ॐ शान्ति शान्ति शान्तिः ॐ इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शं चतुष्पदे